श्रीविष्णवे नमः श्रीपरमात्मने नमः श्रीस्वामी समर्थ भगवद्गीता अध्यायपन्ध्रा वा श्रीभगवान् उवाच पूर्वमूलमधा शाखम् अश्वत्थं प्राहुर्व्यन्दांसि यस्य पर्णानि यस्य सवेद सवेदवेद अधश्चोद्वं प्रसृतास्तस्य शाखा धुन प्रवृद्धा विषये प्रवाला अधश्च मूलान्नु सन्ततानि कर्मानुबन्धिनी मनुष्यलोके न रूपमस्ये हततोपलभ्यते न तु न चादेन च सम्प्रतिष्ठा अश्वत्थमेनं सुविरौण असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परि मार्गितव्यं गता न निवर्तनी भूया तमेव जाग्रं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसृता पुराणी निर्माणमोहाजितसङ्गदोषा अधात्मनित्या विनित्कृत्तकामा द्वन्द्वेर्मुक्ता सुखदुःखसज्ज्ञे प्रगच्छन्त मूढा पदमव्ययं तत् न तद्भासयते सूर्यो न शशाङ्गो न पावका यदत्वान निवर्तन्ते तद्धाम परमं मम ममेवांशो जीवलोके जीवभूता सनातना मनशष्ठानि इन्द्रियाणि प्रकृतिस्थानीकर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरा ग्रहिद्वैतानि संयाति वायुर्गन्धानि भाषयात् श्रोत्रं चक्षुस्पर्शनं च रसनं धानमेव च अधिष्ठाय मनश्चायन् विषयानुपसेवते स्थितं वापि भुजानं वा गुणाद्वितं पश्यन्ति ज्ञानचक्षुषा यतन्तो योगिनश्चेनम् पश्यन्त आत्मन्यवस्थितं यतन्तोत्पकृतान् मानो नैनं पश्यत्य चेतसा यदादित्यगतं तेजो जगद्भासेतेऽखिलं यच्च इन्द्रमसि यच्चाग्नो तत्तेजो विद्धिमामकं गामाविष्यं च भूतानि सजा, पुष्काणि चौधी सर्वा सोमो भूत्वा रसात्मका अहं वैश्वानुरो भूत्वा प्राणिनो देहमाश्रिता प्राणापानसमायुक्ता पचामन्यं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मता स्मृतिर्ज्ञानं च वेदैश्च सर्वैरहमेव वे वेद्यो वेदान्त कृद्वेद दविदेव चाह द्वाविं पुरुषो लोके शरच्चारक्ष एव च क्षरः सर्वाणि भूतानि कुटस्थोक्षर उच्यते उत्तमा पुरुषस्वन्या परमात्मेत्युदाहृता यो लोकत्रयामाविश्य बिभर्तव्य ईश्वरः यस्माक्षरमतितोऽहम् क्षरादपि चोत्तमा अतोऽस्मि लोकवेदे च रचिता पुरुषोत्तमं यो मामेवमसम्मूढो जानाति पुरुषोत्तमं स सर्वविद्भजति मा सर्वभावेन भारत इति गुह्यतमं शास्त्रमिदमुक्तं मया नघ एतद् बुद्धा बुद्धिमान्सा कृतकृतश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमो योगो नाम पञ्चदशब्धाया श्रीस्वामी समर्थ श्रीविष्णवे नमः श्रीपरमात्मने नमः